श्री गणेशाय नमः। श्री शिव महापुराणे तृतीयायां शतरुद्रसंहितायाम् अथाष्टविंशोऽध्याय। नन्दीश्वर उवाच। शिनु प्राज्ञ प्रवक्ष्यामि शिवस्य परमात्मना अवतारं परानन्दं यतिनाथाह्यवं मुने अर्बुदाचल संगेतु पर्वते भिलवंशज आहुकक्ष तदभ्यासे वसति सम्मनीश्वर तत्पत्नी हाहुका नाम बभूव किल सुव्रता भावती महाशैवा वासतां तौ शिवपूजको कस्मिंश्चित् समये बिल्ला शिवभक्तिरत सदा आहारार्थं स्वपत्न्याक्ष सुदूरं स गतो मुने एतस्मिन्नन्तरे तत्र गेहे भिल्लस्य शङ्करा भूत्वा यतिवपुसायं परीक्षार्थ समाययो तस्मिन्नवसरे तत्र जगाम स गृहाधिपा पूजनं च यतीशस्य चकार प्रेमता सुधी तदावस्य परीक्षार्थ यतिरूप स शङ्करा महालीलाकार प्रीतया भीतं प्रोवाच दीनगी यतिनाथ उवाच अद्य सत्लं निवासार्थं देहि मे प्रातरेव हि यास्यामि स्वर्थाभिर् स्वस्ति स्यात् तव सर्वदा भिन्वाच सत्यं प्रोक्तं तव्या स्वामी शृणु मद्वचनं च ते अतिस्वल्पं सत्लं मे हि स्यान्निवास कथं तव नन्दीश्वर उवाच इत्युक्तः स यतिस्तेन गमनाय मतिं दधे तावदिल्या प्रोक्तं स्वामिनं संविचार्य वै भिल्लुयु अवाच स्वामिन् देहि यते स्थानं विमुखं कुरु मातिथं गृहधर्म विचाराय त्वमन्यथा धर्म संशय स्थीयतां ते गृहाभ्यन्त सुखेन यतिना सह अहं बहिः स्थितिं कुर्या मायुधानि बृहन्त्यपि नन्दीश्वर उवाच तस्यास्तद्वचनं श्रुत्वा बिल्वचा धर्मान्वितं शिवं स्वपत्न्या मनसा तेन भिल्लेन च विचारितं स्त्रियं बहिक्ष निष्कास्य कथं स्तेयं मया गृह यतेरन्यत्र गमनं धर्मकर्मात्मना तुय्यम्पयुज्यतं नैव सर्वथा गृहमेधिना यदावि तद्वेदेव मया स्थेयं गृहादहि इत्याग्रहं तदा कृत्वा गृहान्त स्थाप्य तौ मुदा स्वायुधानि च संस्थाप्य भिल्लोत्तिष्ठत् गृहाद्वहि रात्रौ तं पशवः क्रूरा हिंसका सम्पीडयन्तिनापि च यथाशक्ति कृतो यत्नो महास्तदा एवं यत्नं प्रकुर्वान् स भिल्लो बलवानपि प्रारब्धत् प्रेरितेर् हिस्सैर्बलादासीच भक्षिता प्रातरुत्थाय स यदि दृष्ट्वा हिंसैक्ष भक्षितं भिलं वनेचरं तं वै दुःखितोऽभूदिव हि दुःखितं तं यतिं दृष्ट्वा भिल्ली सा दुःखितापि हि धैर्यात् दुःखं सृहृत्यं वचनं चेदं ब्रवीत् भिल्युवाच किमर्थं क्रियते दुःखं भद्रं जातं यतेऽधुना धन्योऽयं कृत्यक्ष यज्जातो मृत्युरीदृश अहं चैनं गमिष्यामि भस्म भूत्वा न लेयते चिन्ताकार्य सुप्रीत्या स्त्रीणा धर्म सनातना इति त्वच्चनं श्रुत्वा हितं मत्वा स्वयं यति चिन्तां व्यर्चयत् सा हि प्रविवेश स्वधर्मत एतस्मिन्नन्तरे साक्षात् पुरा प्रादुर्भूचिच्छव धन्य धन्य इति प्रीत्या प्रशंसन्ता हरो ब्रवीत् हरुवाच वरं ब्रूहि प्रसन्नोऽस्मि त्वदाचरणोच्चरन्तो नघे त्वादयं न वे किञ्चिदस्योऽहं ते विशेषता नन्दीश्वर उवाच तच्छ्रुत्वा शम्भुवचनं परमानन्ददायकं सुखं प्राप्तं विशेषेण न किञ्चित् समरण्ययो तस्यास्त
गतिमालक्ष्य सुप्रसन्नो हरोऽभवत्। उवाच च पुनः शम्भुर्वरं ब्रूहि इति तां प्रभु शिवुवाच अयं यतीक्ष मद्रूपो हंसरूपो भविष्यति पर्जन्मनि वामृत्या संयोगं कारयिष्यति विलक्षवीरसेनस्य नैषधे नगरे वरे महान् पुत्रो नलो नाम भविष्यति न संशय त्वं सुता भीमराजस्य वैदर्भे नगरे नघे दमयन्ती च विख्याता भविष्यसि गुणान्विता युवां चोभौ मिलित्वा च राजभोगं सुविस्तरं भुक्त्वा मुक्ति च योगीन्द्रैर्लपस्येथे दुर्लभां ध्रुवं नन्दीश्वरुवाच इत्युक्त्वा च स्वयं शम्भुर्लिङ्गरूपो भवतदा तस्मान् चलितो धर्मात् चलेश इति संवृता स भिल्ल आहुक्षापि वीरसेन सुतोऽभवत् नैषधे नगरे तात नलनामा महानृप आहुका सा महाभिल्ली भीमस्य तनयाभवत् वैदर्भे नगरे राज्ञो दमयन्तीति विक्षुता यतिनाथा हव्यसोऽपि हंसरूपो भविष्यव विवाहं कारयामास दमयन्त्या नलेन वै पूर्वसत्काररूपेण महापुण्येन शङ्करा हंसरूपं विद्यायैव ताभ्यां सुखं दात् प्रभु शिवो हंसावतारो हि नानावार्ताविचक्षणा दमयन्तया नल्यस्यापि परमानन्ददायका इदं चरित्रं परं पवित्रं शिवावतारस्य पवित्रकीर्ते यतीशसर्गस्य महादुतं हि हंसाहस्यापि विमुक्तिदं हि यतीश ब्रह्म हंसाख्यावतारचरितं शुभं शृणुयाश्रवयेद्यो हि स लभेत परमागतिम् इदमाख्यानमनघं सर्वकामफलप्रदं स्वर्गं यस्य मायुष्यं भक्तिवर्धनमुत्तमं श्रुत्वैतचरितं शम्भोर्तिहंस स्वरूपयो इह सर्वसुखं भुक्त्वा सौनतेशपुरं व्रजेत् इति श्रीशिवमहापुराणे तृतीयाशतरुद्रसंहितायां यतीनाथब्रह्महंसस्य शिवावतारचरितवर्णनं नाम अष्टविंशोऽध्यायः। अथैकोनत्रिंशोऽध्याये नन्दीश्वर उवाच सनत्कुमार शम्भोस्त्व अवतारं परं शृणु नभज्ञानन्दं कृष्ण दर्शनाहव्यमुत्तमम् इक्ष्वाकुप्रमुखा आसङ्क्षाददेवसुताक्षये नभगस्तत्र नवमो नाभगस्तत्सुतस्मृत अम्बरीषसुतस्तस्य विष्णुभक्तो बभूव स यस्योपरि प्रसन्नो भूदुर्वासा ब्रह्मा भक्तिता पिता महोऽम्बरीषस्य नभगो य प्रकीर्तिता तच्चरित्रं शृणु मुने यस्मै ज्ञानमदाचिवा नभगो मनुपुत्रस्तु पठनार्थसु बुद्धिमान् चक्रे गुरुकुले वासं बहुकालं जितेन्द्रिये एतस्मिन् समेते वै इक्ष्वाकुप्रमुखा सुता तस्मै भागं कल्प्यैव भेजुर्भागान्निजान् क्रमात् स्वं स्वं भागं गृहीत्वा ते बुभुजुराज्यमुत्तमम् अविषादं महाभागा पित्रादेशात् सुबुद्धये सपाक्षादागस्तत्र ब्रह्मचारी गुरुस्थलात् नभगोदीत्य सर्वाक्ष साङ्गोपाङ्गा श्रुतिक्रमात् भ्रान्तृन्वलोक्य नभगो विभिक्तांस कलान्निजान् दायार्थी प्राह तान् स्नेहादिक्ष्वाकु प्रमुखान्मुने नभगुवाच भ्रातरो भक्तकमहं दायं कृत्वा यथा तं सर्वे विभक्ता सुप्रीत्या स्वदायार्थगताय च तदा विस्मृतस्माभिरीदानी पित्रं तव विभजामो वयं भागं तं गृहाण न संशया तच्छ्रुत्वा भ्रातवचनं नभग परविस्मृत तदोपकण्ठमागत्य पित्रं सम्भाषत एतात् भ्रातर् सर्वे
त्यक्त्वा माव्यभञ्जङ्क्षते पठनार्थं गच्छाहं ब्रह्मचारी गुरुकुले तत आगत्य मे पृष्ठा दायदानार्थमादरात् ते त्वामुचुर्विभागं मे तदर्थमहमागता नन्दीश्वरवाच तदा कर्ण्यवचस्तस्य पिता तं प्राह विस्मिता आख्यास्य श्राद्धदेवास सत्यधर्मरतं मुने मनुरुवाच तदुक्तम् आदृतास्तात् प्रतारन्करं हि तत् न हावं परमं दायं स्वर्था भोगसाधनं तथापि दायभावेन ततोऽहं ते प्रताविभितव्ये जीवनोपायं वदामि शृणु तत्त्वतः सत्रमाङ्गीरसा विप्रा कुर्वन्त्यद्य सुमेधस तत्र कर्माणि मोहान्ति षष्ठं षष्ठमः प्रति तत्र त्वं गच्छ नभग तान् शुंशस् महाकवे सूक्ते ते वैक्षदेवे हि सत्र शुद्धं हि तद्वेत तत्कर्मणि समाप्ते हि सर्वयान्तो ब्राह्मणाक्षते धनं दास्यन्ति ते तुष्टा स्वसत्र परिशेषितं नन्दीश्वरवाच तदा कर्ण्य पितुर्वाक्यं नभग सत्यसारवान् जगाम तत्र सुप्रीत्या यत्र तत्सत्रमुत्तमं तदा कर्मणि मुने सत्रे तस्मिन् मानवा सूक्ते ते वैषदेवे हि प्रोवाच स्पष्टत् श्रुति समाप्ते कर्मणि ततो विप्राङ्गिर्साक्षते तस्मै दत्त्वा ययुस्वर्ग स्वं स्वं सत्राविशेषितं तत्तदा स्वीकरिष्यन्त सुसत्र परिशेषितं विज्ञाय गिरिशा सद्य आविर्भूतसदूतीकृत सर्वाङ्गसुन्दरं श्रीमान् पुरुषो कृष्ण दर्शन भावं समीक्षितुं भागं दातुं ज्ञानं परं च तत् अथो स शङ्कर शम्भु परीक्षाकर ईश्वर उवाच चोत्तरतो भयेतय न भगं तं हि मानवम् ईश्वरवाच कस्त्वं गृहासि पुरुष ममेदं वास्तुकं वसु प्रेषित केन तत्सर्वं सत्यं वद ममाग्रत नन्दीश्वरवाच तच्छ्रुत्वा तद्वचस्तात मानवो नभगा कवि प्रत्युवाच विनीतात्मा पुरुषं कृष्ण दर्शनं नभगवाच ममेद मृषिभिर्दर्तं वसुयज्ञतं खलु कथं वार्यसेमा त्वं गृहान्त कृष्ण दर्शनं नन्दीश्वरवाच आकर्ण्य नाभगं वाक्यमिदं सत्यमुदीरितं प्रत्युवाच प्रसन्नात्मा पुरुषा कृष्णदर्शनवाच विवादेशिं न हि नोतात् प्रमाणं जनकस्तव याहि तं पृच्छ स ब्रूयात् ततः प्रमाणं तु सत्यत नन्दीश्वरवाच तदा कर्ण्यवचस्तस्य नभगो मानव कवि आगच्छति पित्रं प्रीत्या तदुक्तं पृष्ठवान् मुने पुत्रोदितं समाकर्ण्य श्राद्धदेव स वै मुने समृत्वा शिवपदाम्भोजं प्राप्तसंहृतिरुवाच तं मनुरुवाच हेतात श्रीमद्वाक्यं स देव पुरुषः शिव तस्यैव सकलं वस्तु यत्प्राप्तं विशेषता अध्वरोवर्हृतं वस्तु रुद्रभाग प्रकीर्तिता इत्यपि प्राज्ञवादो हि कचिजातस्तदिच्छया स देव ईश्वर सर्वं वस्तवहर्ति न संशया यज्ञावशिष्टं किमुत परं तस्येच्छया विभो अनुग्रहात् माया तस्तव तद्रूपत् प्रभु तत्र त्वं गच्छ नभग प्रसन्नं कुरु सत्यतः क्षमापय स्वापराधं सुप्रणम्य स्तुतिं कुरु सर्वप्रभु स एवेशो यज्ञाधीशोऽखिलेश्वर विष्णुब्रह्मादयो देवा सिद्धा सर्वर्षयोऽपि तदनुग्रहस्तस्तात् स्मर्था सर्वकर्मणि किं बहुक्तयात् मज्श्रेष्ठ गच्छ तत्राशु माचिरं प्रसादय महादेवं सर्वथा सकलेश्वरं नन्दीश्वरवाच इत्युक्त्वा स
मनुष्राददेवक्षतनयं द्रुतं प्रेषयामास निकटं शम्भोऽसोऽपि समेत्य तं नभःकक्षप्रणम् याशु साञ्जलिर्नर्तमस्तकप्रोवाच सुप्रसन्नात्मा विनयेन महामती न भगवाच इदं तवेश सर्वं हि वस्तु त्रिभुवने हि यत् इत्याह मे पिता नूनं किमुताध्वर्षेषितम् अजानता मया नाथ यदुक्तं तदचोभ्रमात् अपराधं त्वं क्षमस्व शिरसा त्वां प्रसादये इत्युक्त्वा नभः सोऽतीदीनधस्तु कृताञ्जलि तुष्टाव तं महेशानं कृशन्दर्शनमानता श्राद्धदेवोऽपि शुद्धात्मा न तत्साञ्जलिसुधी तुष्टाव तं प्रभु नत्वा स्वापराधं क्षमापयन् एतस्मिन्नन्तरे तत्र विष्णुब्रह्मादये सुरा वासवाद्या समाजग्मु सिद्धाक्षमुनयोऽपि हि महोत्सवं प्रकुर्वन्तः सुकृताञ्जलयोऽखिला तुष्टुर्नर्तका भक्त्या सुप्रणम्य पृथक् पृथक् अथ रुद्रप्रसन्नात्मा कृपादृष्टा विलोक्य तान् उवाच नभगं प्रीत्या सस्मितं कृष्णदर्शन उवाच यते पिता वद्धर्मयं वाक्यं ततु तथैव हि त्वयापि सत्मुक्तं तत्साधुस्त्वं नात्र संशया अतोऽहं सुप्रसन्नोऽस्मि सर्वथा सुव्रतेन ते ददामि कृपया ते हि ज्ञानं ब्रह्म सनातनं महाज्ञानी भवत्वं हि सविप्रो न भगं द्रुतं गृहानवस्थिवदं सर्वं मद्यतं कृपयाधुना हि सर्वसुखं भुड् क्षव निर्विकारं महामते सुगतिं प्रापयस्यसि त्वं हि स्वप्रियकृपया मम नन्दीश्वरवाच इत्युक्त्वा तात भगवान् रुद्रसत्यवत्सला सर्वेषां पश्यतां तेषां तत्रैवान्तर्दधेहरा विष्णुब्रह्मापि देवाद्या सर्वे ते मुनिसतं स्वं स्वं धाम ययुप्रीत्या तस्यै नत्वा दिशे मुदा सपुत्रश्राद्धदेवोऽपि स्वस्थानमगमन्मुदा भुक्त्वा भोगान् सुविपुलान् सोऽन्ते शिवपुरं ययौ इत्थं ते कीर्तितो ब्रह्मान् अवतार शिवस्य हि कृष्णदर्शननामा वै नभगानन्ददायका इदमाख्यानमनघम् भुक्तिमुक्तिप्रदं सतां पठतां शृण्वतां वापि सर्वकामफलप्रदं य एतच्चरितं प्रातः सायं च स्मरते सुधि कविर्भवति मन्त्रयज्ञो गतिमन्ते लभेत् पराम् इति श्रीशिवमहापुराणे तृतीयायां शतरुद्रसहितायां नन्दीक्षरसनत्कुमार संवादे कृष्णदर्शन शिव अवतार वर्णन नामेकोनत्रिंशोऽध्याय अथ त्रिंशोऽध्याय नन्दीश्वर उवाच शिनु त्वं ब्रह्मपुत्राद्यावतारं परमेशितु अवधूतेऽक्षराभं वै शक्रगर्वापहारकं शक्रपुरा हि स गुरुः सर्वदेव समन्विता दर्शनं कर्तुमीशस्य कैलासमगमन्मुने अथ गुरुविन्द्रयोग्यात्वा अगमनं शङ्करस्तयो परीक्षितुं च तद्भावं स्वदर्शनरतात्मनो अवधूतस्वरूपो गुणानालीलाकर प्रभु दिगम्बरो महाभीमो ज्वलदग्निसम्प्रभ सोऽवधूतस्वरूपो हि मार्गमारुह्य सन्तति लम्भमानपटशम्भुर्तिष्ठच्छो भित्ताकृति अथ तो गुरुशक्रो च गच्छन्तो शिवसन्निधिम् अद्राष्टां पुरुषं भीमं मार्गमध्ये दुताकृतम् अथ शक्रो मुने पृच्छत् स्वाधिकारेन्दुर्मदा पुरुषं तं स्वमार्गान्तस्थितं ज्ञाय शङ्करं शक्रुवाच कस्त्वं दिगम्बराकारावधूत कुत आगता किन्नाम विख्यातं तत्त्वतो वद मे चिरं स्वस्थाने संस्थिता शम्भु किं वान्यत्र गतोऽधुना दर्शनार्थं हि तस्यायं गच्छामि स गुरुसुरे नन्दीश्वर उवाच शक्रेणेतं स पृष्ठक्ष
किञ्चिन्नोवाच पुरुषा लीलागृहीतदेहः स शङ्करो मधा प्रभुः शक्र पुनर्पृच्छत्तं नोवाच स दिगम्बर अभिज्ञातगतिशम्भुर्महाकौतुककारका पुनः पुरन्दरो पृच्छत् त्रैलोक्याधिपतीश्वराट् दूषणीमास महायोगी महालीलाकर्षवै इत्थं पुनः पुनः पृष्ठशक्रेण स दिगम्बरानुवाच किञ्चिद्भगवांश शक्रदर्पं जिघांसया अथ चक्रोधदेवेश स्त्रीलोक्यश्रगर्विता उवाच वचनं क्रोधान्त निर्भरतस्य जटाधरम् इन्द्रुवाच पृच्छामानोऽपि मूर्णोत्तरं दत्तवानसि अतस्त्वां हन्नमि वज्रेण कस्ते तत्रास्ति दुर्मते इत्युदीर्य ततो वज्री सनिरीक्ष्य क्रुधाहितं हन्तु दिगम्बरं व्रज मुद्यतं च सचकारः व्रजहस्तं च तं दृष्ट्वा शङ्करं शीघ्रं सदाशिवा चकारस्तम्भनं तस्य वज्रपातस्य शङ्कर ततः स पुरुषाकृत्र करालाक्षो भयङ्कर द्रुतमेव प्रजावाल तेजसा प्रदहन्व्यव बाहुप्रतिष्ठं भुवामन्युनान्तशचीपति समदहात भोगीव मन्त्ररुद्रपराकरं दृष्ट्वा बृहस्पतिसत्त्वेन प्रज्वलन्तं स्वतेजसा पुरुषं तं धियामास प्रणामहरं द्रुतम् कृताञ्जलिपुटो भूत्वा ततो गुरुरुदारधी दण्डवत्को पुनर्नत्वा प्रभुं तुष्टाव भक्तितः गुरुर्वाच देवदेव महादेव शरणागत वत्सला प्रसन्नो भव गौरीश सर्वेश्वर नमोऽस्तु ते मायया मोहिता सर्वे ब्रह्म विष्णवदयो पिते त्वां न जानति तत्त्वेन जानति त्वदनुग्रहात् नदीश्वरवाच बृहस्पतिरिति सत्तुत्वा स तदा शङ्करं प्रभुं पादयामास तस्येषस्य पुरन्दरं तत्स्तात् सुराचार्य कृताञ्जलिरुदारधी बृहस्पतिरुवाचेदं प्रक्षयावनतः सुधी बृहस्पतिरुवाच दीननाथ महादेव प्रणत तव पादयो समुदर च मातत्वं क्रोधं न प्रणयं कुरु तुष्टो भव महादेव पाहीन्द्रं शरणागतं विहीरेश समायाति भालनेत्र समुद्रव नदीश्वरवाच इत्याकर्ण्य वाक्यं वदूताकृति प्रभु उवाच करुणासिन्धुर्विहसन् स दुतीकृत अवधूतवाच क्रोधा च निःसृतं तेजो धारयामि स्वनेत्रतः कथं हि कञ्चुकी सर्प सन्धते च जितां पुनः नदीश्वरवाच इति श्रुत्वा वचस्तस्य शङ्करस्य बृहस्पति उवाच साञ्जलिर्भूयो भावयाकुलमानसा बृहस्पतिरुवाच ये देव भगवन् भक्तानुकम्प्या सदैव हि भक्तवत्सलन् नामेति स्वं सत्यं कुरु शङ्कर क्षेपतु मन्यत्र देवेष्वतेजोत्य युग्रमर्षसि उदरता सर्वभक्तानां समुद्रपुरन्दरं नदीश्वरवाच इत्युक्तो गुरुणा रुद्रो भक्तवत्सल नाम भाग प्रत्युवाच प्रसन्नात्मा सुरेजयं प्रणतार्तिहा रुद्रवाच प्रीतस्तेऽहं सुराचार्य ददामि वरमुत्तमम् इन्द्रस्य जीवदानेन जीवेति त्वं प्रथाव्रजम् समुदूतो नल्योऽयं भालनेत्रात् सुरासः इनं त्यक्ष्याम्यहं दूरे यथेन्द्र नैव पीडयेत् नदीश्वरोवाच इत्युक्त्वा स करे धृत्वा स्वतेजो नलमद्भुतं बालनेत्रसमुद्भूतं प्राक्षिपल्वनाम्भसि अथो शिवस्य ततेजो बालनेत्रसमुद्रमं क्षिप्तं च लवनाम्भोधो सद्यो बालबभूवः
स जलन्धरनामा भूतिसन्धुपुत्रो सुरेश्वर त्वं जघान महेशानो देवप्रार्थनया प्रभु इत्थं कृत्वा सुचरितं शङ्करो लोकशङ्कर अवधूतस्वरूपेण ततः श्रान्तहृतोऽभवत् बभूव सकला देवा सुखिना क्षातिनिर्भया गुरुशक्रो भयान्मुक्तो जगमतु सुखमुत्तमम् यदर्थे गमनोद्युक्तो दर्शनं प्राप्य तस्य तो कृतार्थो गुरुशक्रो हि स्वस्थानं जगमतुमर्द अवधूतेऽक्षराः वो अवतारस्ते कथितो मया परमेशस्य परमानन्द खलदण्डदा इदमाख्यानमनघं यशस्यं स्वर्गमेव च भुक्तिमुक्तिप्रदं दिव्यं सर्वकामफलप्रदं य इदं शृणुया नित्यं श्रावयेदासमाहिता इह सर्वसुखं भुक्त्वा सोऽन्ते शिवगतिं लभेत् इति श्रीशिवमहापुराणे तृतीयायां शतरुद्रसहितायां नन्दीश्वर सनत्कुमार संवादे अवधूतेश्वर शिव अवतार चरित्र वर्णन नाम 3 अध्याय।